श्रीनागस्तोत्रम्। ब्रह्मलोके च ये सर्पः शेषनागः पुरोगमः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पः तक्षकः प्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पः अस्तिकेनाभिरक्षितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पः कार्कोटप्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पः वैतरण्यां समाश्रितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। ये सर्पः पर्वतेषु धारिषन्धिषु संस्थितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पः प्रचरन्ति च। नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पः बिलसंस्थिता। नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पः अनन्तादिमहाबलः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पः शेषनागः पुरोगमः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पः तक्षकः प्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पः अस्तिकेनाभिरक्षितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पः कार्कोटप्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पः वैतरण्यां समाश्रितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। ये सर्पः पर्वतेषु धारिषन्धिषु संस्थितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पः प्रचरन्ति च। नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पः बिलसंस्थिता। नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पः अनन्तादिमहाबलः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पः शेषनागः पुरोगमः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पः तक्षकः प्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पः अस्तिकेनाभिरक्षितः। नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पः
कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिषन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिता नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः अस्तिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिषन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिता नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः अस्तिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिषन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिता नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीतः
प्रसन्ना सन्तु मे सदा। ब्रह्मलोके च ये सर्पः शेषनागः पुरोगमः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। रुद्रलोके च ये सर्पः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पः अस्तिकेनाभिरक्षितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। धर्मलोके च ये सर्पः वैतरण्यां समाश्रितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। ये सर्पः पर्वतेषु धारिषन्दिषु संस्थितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पः प्रचरन्ति च नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। पृथिव्यां चैव ये सर्पः बिलसंस्थिता नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पः अनन्तादिमहाबलः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। ब्रह्मलोके च ये सर्पः शेषनागः पुरोगमः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। रुद्रलोके च ये सर्पः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पः अस्तिकेनाभिरक्षितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। धर्मलोके च ये सर्पः वैतरण्यां समाश्रितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। ये सर्पः पर्वतेषु धारिषन्दिषु संस्थितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पः प्रचरन्ति च नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। पृथिव्यां चैव ये सर्पः बिलसंस्थिता नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पः अनन्तादिमहाबलः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। ब्रह्मलोके च ये सर्पः शेषनागः पुरोगमः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। रुद्रलोके च ये सर्पः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पः अस्तिकेनाभिरक्षितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पः कार्कोटप्रमुखाश्च ये
नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिषन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिता नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः अस्तिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिषन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिता नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः अस्तिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिषन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिता नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा ब्रह्मलोके च ये सर्पाः
शेषनागः पुरोगमः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा विष्णुलोके च ये सर्पः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा रुद्रलोके च ये सर्पः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा सर्पसत्रे च ये सर्पः अस्तिकेनाभिरक्षितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा प्रलये चैव ये सर्पः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा धर्मलोके च ये सर्पः वैतरण्यां समाश्रितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा ये सर्पः पर्वतेषु धारिषन्धिषु संस्थितः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पः प्रचरन्ति च नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्नः सन्तु मे सदा पृथिव्यां चैव ये सर्पः बिलसंस्थिता नमस्तेस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा रसातले च ये सर्पः अनन्तादिमहाबलः नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्ना सन्तु मे सदा इति श्रीनागस्तोत्रं सम्पूर्णम्।